उत्तरपदार्थप्राधान्यं तत्पुरुषस्य इति उक्तम्। अत एव अतस्मै ब्राह्मणाय असशिवः इत्यादौ सर्वनामकार्यम्। अत एव उत्तरपदस्य आरोपितप्रवृत्तिनिमित्तत्वस्वीकारादेव अत एव उत्तरपदस्य आरोपितप्रवृत्तिनिमित्तत्वस्वीकारादेव अतस्मै असः इत्यादौ सर्वनामकार्यम् इति। अतस्मै न सः असः तस्मै अतस्मै तत्र तच्छब्दस्यैव आरोपितप्रवृत्तिनिमित्तत्वं बोध्यते। तच्छब्देनैव तच्छब्दस्यैव आरोपितप्रवृत्तिनिमित्तत्वं बोध्यते। अतः तस्य सर्वनामसंज्ञा भवति। नामसंज्ञायां ङेः स्मै इत्यादेशः भवति। त्यदादीनामः इति सूत्रेण आकारादेशोऽपि भवति। अतस्मै इत्यत्र असः इत्यत्र उभयत्रापि त्यदादीनामः इति अकारादेशो वक्तव्यः। अतस्मै इत्यत्र सर्वनाम्नः स्मै इति सूत्रेण स्मै इत्यादेशो वक्तव्यः। तदुभयमपि उत्तरपदस्य आरोपितप्रवृत्तिनिमित्तत्वस्वीकारादेव सिद्ध्यति। यदि नञः भेदवाचकत्वम् उच्यते तर्हि नञ्भेदवाचकः इति नञः वाचकत्वम् उच्यते तर्हि उत्तरपदस्य तच्छब्दस्य नञः एव प्राधान्यं स्यात्। उत्तरपदस्य तच्छब्दस्य प्राधान्यं न स्यात्। तच्छब्दस्य प्राधान्याभावे अधिक्रान्तः सर्वम् अधिसर्वः तस्मै अधिसर्वाय देहि इत्यादिवत् अत्र सर्वनामकार्यं न स्यात् इति दोषः। यदि नञः प्राधान्यं नञर्थस्य प्राधान्यम् उत्तरपदस्य तु प्राधान्यं नास्ति, आरोपितार्थत्वं नास्ति तर्हि नञः प्राधान्यात् उत्तरपदं तच्छब्दार्थबोधकं गौणं स्यात्, अप्रधानं स्यात्, विशेषणीभूतं स्यात्। एवं विशेषणीभूते तु संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति सूत्रेण सर्वनामसंज्ञा स्यात्। तत्र उदाहरणमुक्तं सर्वमधिक्रान्तः अधिसर्वः तस्मै अधिसर्वाय देहि इत्येव रूपम्। अधिसर्वाय तत्र सर्वशब्दस्य प्राधान्याभावात् सर्वशब्दस्य उपसर्जनीभूतत्वात् संज्ञोपसर्जनीभूतास्तु न सर्वादयः इत्यनेन तस्य सर्वनामत्वं नास्ति। सर्वनामत्वाभावात् सर्वनाम्नः स्मै इति सूत्रेण स्मै इत्यादेशोऽपि न भवति। आदिसर्वाय देहि इत्येव रूपम्। तद्वदत्रापि अतस्मै इत्यत्र स्मै आदेशो न स्यात्। असः इत्यत्र त्यदादीनामः इति आकारादेशोऽपि न स्यात् इति दोषः। तादृशदोषपरिहारः भवति निपादानां द्योतकत्वस्वीकारात् उत्तरपदस्य आरोपितप्रवृत्तिनिमित्तत्वस्वीकारात् इति। प्रवृत्तिनिमित्त आरोपस्तु सदृशे एव भवति इति पर्युदासः सदृशग्राही इति प्रवादः। आरम्भे इत्युक्तं पर्युदासः सदृशग्राही इति। तत् कथमुच्यते इति चेत् उत्तरपदस्य आरोपितप्रवृत्तिनिमित्तत्वम् इत्युक्तम्। आरोपश्च सदृशे एव भवति इत्यतः अब्राह्मणः इत्युक्तौ ब्राह्मणभिन्नत्वे सति ब्राह्मणसदृशः क्षत्रियादिः गृह्यते इति पर्युदासः सदृशग्राही इति उच्यते। प्रवादः वादः भवति। पर्युदासे निषेधस्तु आर्थः तत्र उच्यते। अब्राह्मणः इत्युक्तौ ब्राह्मणसदृशः इत्यर्थस्य प्रतीतिः वर्तते इत्युक्तं। परन्तु अब्राह्मण इत्युक्ते अयं न ब्राह्मणः इति न ब्राह्मणः इत्येव विग्रहः न ब्राह्मणः अब्राह्मणः। तथा च अयं न ब्राह्मणः इति प्रतिषेधः तत्र बुध्यते। तत् कथम् इति चेत् प्रतिषेधस्तु आर्थ एव इति। निषेधस्तु आर्थ एव अर्थात् एवं भवति। ब्राह्मणसदृशः इत्युक्ते आरोपितब्राह्मणत्वान् इत्युक्ते आरोप एव
वस्तुतः अयं न ब्राह्मणः इत्यर्थस्य बोधः भवति इति आर्थः तत्र निषेधः। शब्दतः आरोपितत्वम् अर्थः, अर्थतः प्रतिषेधः अर्थः इति। अन्यस्मिन् अन्यधर्मारो वस्तु आहार्यज्ञानरूपः। अन्यस्मिन् अन्यधर्मारोपः कथं भवति? अब्राह्मणे ब्राह्मणत्वधर्मः कथम् आरोप्यते? अयम् आरोपितब्राह्मणत्ववान् इति अस्माभिरुच्यते। अब्राह्मणः इत्युक्तौ अयं क्षत्रियः, अयं मनुष्यः आरोपितब्राह्मणत्ववान् इत्युच्यते। तत्र अन्यस्मिन् ब्राह्मणभिन्ने अन्यधर्मारोपः ब्राह्मणत्वधर्मारोपः कथम् इति संशयः। अन्यस्मिन् अब्राह्मणे अन्यधर्मः ब्राह्मणत्वधर्मः, ब्राह्मणत्व इति धर्मः कथम् आरोप्यते इति चेत् ज्ञानरूपमिति। आहार्यशब्दस्य अर्थः उच्यते बाधाकालिकम् इच्छाजन्यज्ञानम् आहार्यम् इति। बाधाकालिकम् इच्छाजन्यज्ञानम् आहार्यम् इति। तत्र बाधः वर्तते इति ज्ञानम् अस्त्येव। अस्मिन् उक्तौ बाधः वर्तते इति ज्ञानम् अस्त्येव, तथापि इच्छाजन्यं ज्ञानं तत्र भवति। अब्राह्मणे ब्राह्मणत्व आरोपे च अयं न ब्राह्मणः इति बाधज्ञानं तत्र अस्त्येव। एवमपि एवं बाधज्ञाने सत्यपि अयम् आरोपितब्राह्मणत्ववान् इति अन्यधर्मः तत्र आरोप्यते। अतः आहार्यज्ञानं तत्र वर्तते इति वृद्धाः। सादृश्यादयस्तु प्रयोगोपाधयः पर्युदासेतो आर्थाः तदुक्तं हरिणा। सादृश्यादयस्तु सादृश्यादयः आरोपे निमित्तम् इत्युच्यते। तद्भिन्नत्वे सति तत्सदृशः इत्युच्यते। अतः अब्राह्मण इत्यस्य ब्राह्मणभिन्नत्वे सति ब्राह्मणसदृशः क्षत्रियः मनुष्यः इत्युच्यते। भाष्येपि अब्राह्मणमानय इत्युक्तौ न लोष्टमानीय कृति भवति इत्युच्यते। अब्राह्मणमानय इत्युच्यते तत्र लोष्टः आनीयते। लोष्टमानीय मया ब्राह्मणः आनीतः इति वक्तुं न शक्यते, अब्राह्मणः आनीतः इति वक्तुं न शक्यते इति तत्र उक्तम्। अतः सादृश्यादयः तत्र वर्तन्ते। सादृश्यादीनां वर्तमानत्वे एव आरोपार्थः भवति। आरोपितधर्मवत्वं तु कुत्रैव भवति? सादृश्यादिकं यत्र तत्रैव भवति। तादृशसादृश्यादिकं तु सादृश्यादिकं तु प्रयोग उपाधयः इति। प्रयोग उपाधयः तादृशाधिकं सादृश्याधिकम् आश्रित्यैव एवं प्रयोगः भवति। सादृश्याधिकम् सादृश्याधिकम् आदि अत्र वक्ष्यते। सादृश्याधिकम् आश्रित्यैव अत्र आरोपः भवति इति प्रयोगोपाधयः। पर्युदासेतो आर्थिकः। पर्युदासे निषेधः उच्यते। सः निषेधस्तु आर्थिक एव, न तु शब्दधर्मेण कृतः इति। तदुक्तं हरिणा। तत्सादृश्यम् अभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च नञर्थाः षट् प्रकृतिताः इति। नञर्थाः षट् प्रकृतिताः, षट् अर्थाः नञः वर्तन्ते। तत्सादृश्यं सर्वत्रापि तच्छब्देन येन सहितः नञ्युच्यते तस्य ग्रहणं। तत्सादृश्यं तदल्पत्वम् इत्यादौ तच्छब्देन येन सह नञ्युच्यते तस्य शब्दस्य ग्रहणं। तत्सादृश्यं तदभावः तद अन्यत्वं तस्माद् अन्यत्वं तद अल्पता तस्य अल्पता अप्राशस्त्यं तस्य प्राशस्त्यं नास्ति तस्य निन्दा वर्तते तत्प्राशस्त्यं विरोधः तद्विरोधः इति नञर्थाः षट् प्रकल्पिताः। उदाहरणानि उच्यन्ते। तत्सादृश्यं गर्दभे अनश्योयम् इत्यादौ। गर्दभे अनश्योयं।
गर्दभं दृष्ट्वा उच्यते अयम् अनश्वः इति। तत्र अश्वसादृश्यं वर्तते, तत् सादृश्यम् अश्वसादृश्यं वर्तते, सादृश्यम् आश्रित्य तत्र अनश्वः इत्युच्यते। तथा च आरोपित अश्वत्ववान् इति शब्दतः बोधः। सर्वत्रापि शब्दतः बोधः भिन्नः, अर्थतः बोधः भिन्नश्च भवति। अत्र शब्दतः एवंविधबोधः जायते आरोपित अश्वत्ववान् अयम् इति। अर्थतः तु अश्वभिन्नः, तद्भिन्नत्वम् अश्वभिन्नः इत्यर्थः। तद्भिन्नत्वम् अभावस्तु प्रसज्यप्रतिषेधे वक्ष्यते। तदन्यत्वम् अमनुष्यं प्राणिनम् आनय इत्यादौ। तदन्यत्वम् अमनुष्यं प्राणिनम् आनय, मनुष्यभिन्नत्वे सति मनुष्यसदृशं प्राणिनम् आनय, अथवा आरोपितमनुष्यत्ववन्तं प्राणिनम् आनय, आरोपितमनुष्यत्ववन्तं प्राणिनम् आनय इति। तथा च जीवयव प्राणिरेव आनीयते, जीविरेव आनीयते, न तु अन्यथा कश्चित् न आनीयते। तदल्पत्वम् अनुदरा कन्या, अनुदरा कन्या तस्याः उदरो न वर्तते, उदरविहीनः कोऽपि स्यात्। अतः तत्र अनुदरा इत्यनेन कस्य अर्थस्य प्रतीतिः इति चेत् अर्थात् स्थूलत्वनिषेधेन उदरस्य अल्पत्वं गम्यते। आरोपित उदरवती इत्येव अर्थः। आरोपित उदरवती आरोपित उदरवती इति उक्ते तस्याः उदरत्वं नास्ति इति प्रतीतिः स्यात्। अतः तत्र उच्यते अर्थात् स्थूलत्वनिषेधेन, स्थूलोदरत्वमेव निषिध्यते। स्थूलोदरस्य निषेधेन च अल्पोदरत्वं गम्यते। कृशगात्री इत्यर्थः, कृशोदरी इत्यर्थः गम्यते इति यावत्। अप्राशस्त्यं ब्राह्मणे अब्राह्मणोऽयम् इति। पूर्वम् अब्राह्मणः इति उक्तं, तत्र क्षत्रियादौ विषये अब्राह्मणः इति उक्तम्। आरोपितब्राह्मणत्ववान् इत्यर्थोऽपि उक्तः। अत्र तु ब्राह्मणे एव अयम् अब्राह्मणः इत्युच्यते, ब्राह्मणे एव अब्राह्मणः इत्युच्यते। तत्रापि आरोपितब्राह्मणत्वं वर्तते, वस्तुतः तत्र ब्राह्मणत्वं नास्ति, आरोपितब्राह्मणत्वमेव वर्तते, वस्तुतः ब्राह्मणत्वं तत्र नास्ति। कुतः? सः निन्द्यः भवति। अप्राशस्त्यम्, अप्रशस्तः ब्राह्मणः, अप्रशस्तः ब्राह्मणः, अतः तस्य ब्राह्मण्यं नास्ति इति द्योत्यते। तथा च अप्राशस्त्यं निन्दा, ब्राह्मणस्य निन्दा गम्यते इत्यर्थः। विरोधः असुरः अधर्मः इति प्रयोगे, न सुरः असुरः, सुरविरोधी इत्यर्थः। आरोपितसुरत्ववान् असुरः शब्दतः, अर्थतः तु सुरविरोधी इत्यर्थः। अधर्मः धर्मविरुद्धः इति अर्थः। इदानीं पर्युदासप्रसज्यप्रतिषेधयोः मिथः भेदः प्रतिपाद्यते। पर्युदासस्तु स्वसमभिव्याहृतपदेन सामर्थ्यात् समस्त एव। पर्युदासः समर्थ एव उपलभ्यते, समस्त एव उपलभ्यते। पर्युदासस्य उत्तरपदेन सह सामर्थ्यमस्ति, अतः उत्तरपदेन सह समस्त एव उपलभ्यते। पर्युदासः यत्र उत्तरपदेन नञ् इति पूर्वमेव उक्तं। पर्युदासस्तु यत्र उत्तरपदेन नञ्, नञ् यत्र उत्तरपदेन अन्वेति तत्रैव पर्युदासः। अतः नञ् उत्तरपदेन अन्वेति इत्युक्तत्वात् नञः उत्तरपदेन सामर्थ्यं वर्तते। समर्थपदविधि इत्यधिकारे विहितः समासोऽपि तत्र भवति। समस्त एव उपलभ्यते इति अत्र उच्यते, कदाचित् तु समस्तः न भवति इत्यपि वक्ष्यते। अतः पूर्वमुच्यते समस्त एव उपलभ्यते इति। क्वचित् तु
യജതിഷു യയജാമഹം കരോതി നാനുയാജേഷു ഇത്യാദൗ ഖടഃ ആപടോ ഭവതി ഇത്യർത്ഥേ ഖടോ ന പടഃ ഇത്യാദൗ ച സമാസ വികൽപ്പാത് അസമാസോപി ക്വചിത്തു അസമസ്തോപി ദൃശ്യത്തെ ക്വചിത്തു സമാസാഭാവേപി നഞ്ഞത് തത്പുരുഷः ദൃശ്യത്തെ ഇതി. നഞ്ഞത് തത്പുരുഷः സാമാന്യേന സമർത്ഥ ഏവ ഉപലഭ്യത്തെ കദാചിത് തു അസമർത്ഥോപി ദൃശ്യത്തെ. കുത്ര ഇതി ഉച്യത്തെ യജാദിഷു യേയജാമഹം കരോതി നാനുയാജേഷു ഇതി. തത്ര അസ്യ അയമർത്ഥഃ. യജതിഷു യജതി ഇത്യനേന സാമാന്യേന യാഗാനാം ഗ്രഹണം. യേയജാമഹം ഇത്യസ്യ യേയജാമഹ ശബ്ദഘടിത മന്ത്ര ഇത്യർത്ഥഃ. കരോതി ഇത്യസ്യ ഉച്ചാരേതി ഇത്യർത്ഥഃ. ന അനുയാജേഷു നാനുയാജേഷു തഥാ ച ആരോപിത അനുയാജേഷു ഇത്യർത്ഥഃ. ആരോപിത അനുയാജേഷു അർത്ഥതഃ തു അനുയാജഭിന്നേഷു ഇത്യർത്ഥഃ. അനുയാജഭിന്നേഷു യജതിഷു യേയജാമഹ ശബ്ദഘടിതം മന്ത്രം ഉച്ചാരേതി ഇതി വാക്യസ്യ അർത്ഥഃ. അനുയാജ ആരോപിത അനുയാജേഷു യാഗേഷു അർത്ഥതഃ അനുയാജഭിന്നേഷു. ആരോപിത അനുയാജേഷു യാഗേഷു യേയജാമഹ ശബ്ദഘടിതം മന്ത്രം ഉച്ചാരേതി ഇതി വാക്യസ്യ അർത്ഥഃ. തഥാ ച ആരോപിത അനുയാജേഷു ഇത്യുക്തത്വാത് തത്ര പര്യുദാസത്വം വർത്തത്തെ. ന അനുയാജേഷു ഇതി നഞഃ അനുയാജേഷു ഇത്യനേന സഹ സാമർഥ്യമപി വർത്തത്തെ. പരന്തു തത്ര സമാസഃ ന ദൃശ്യത്തെ. ന അനുയാജേഷു നാനുയാജേഷു ഇതി സവർണദീർഘ ഏവ തത്ര ദൃശ്യത്തെ. സമാസഃ ന ദൃശ്യത്തെ. അനനുയാജേഷു ഇത്യാദികം സ്യാത് സമാസേ സതി. അത്ര സമാസഃ ന ദൃശ്യത്തെ. തദ്വത് ഖടോ ന പടഃ ഇത്യത്രാപി സമാസഃ ന ദൃശ്യത്തെ. ഖടോ ന പടഃ തത്ര അർത്ഥഃ ഖടഃ ആപടഃ ഇത്യേവ. ഖടഃ ആപടഃ ഇത്യേവ അർത്ഥഃ. തസ്മിന്നർത്ഥേ ഖടഃ ന പടഃ ഇത്യുച്യത്തെ. ന പടഃ ആപടഃ ഇതി സമാസസ്യ യോഗ്യത തത്ര വർത്തത്തെ. ഖടഃ ന പടഃ ഇത്യുക്തൗ നഞഃ പടശബ്ദേന അന്വയഃ വർത്തത്തെ. ഉത്തരപദേന അന്വയഃ വർത്തത്തെ. ആരോപിത ഘടത്വവാൻ പടഃ ഇതി ആരോപിത പടത്വവാൻ ഘടഃ ഇതി തത്ര വക്തും ച ശക്യത്തെ. അതഃ തത്ര പര്യുദാസത്വം വർത്തത്തെ ഏവ. ഏവം പര്യുദാസത്വേപി തത്ര സമാസോ ന ജാതഃ. ഖടഃ ന പടഃ ഇത്യേവ തിഷ്ഠതി. തത്ര സമാസോ ന ഭവതി. തസ്യ അർത്ഥഃ ഉക്തം ഖടഃ ആപടഃ ഭവതി ഇതി അർത്ഥഃ ഉക്തഃ. ഉഭയत्रापि समासो न भवति. एवं च पर्युदासस्य उत्तरपदेन सह सामर्थ्यात् समस्त एव उपलभ्यते इति उक्तम्. अत्र उक्तयोः उदाहरणयोः तु समासः न दृश्यते. तत् कथम् इति चेत् समासस्यैव वैकल्पिकत्वात् अत्र समासो न भवति इति. अत्र पर्युदासः वर्तते. पर्युदासस्य उत्तरपदेन सामर्थ्यमपि वर्तते. अतः तत्र समासं भवितुं योग्यता अस्त्येव. तथापि समासः न भवति समासशास्त्रस्यैव वैकल्पिकत्वात्. समास आरम्भे एव विभाषा इत्युच्यते. महाविभाषा. अस्मिन् प्रकरणे सर्वत्रापि विभाषाशब्दः अनुवर्तते इत्यतः महाविभाषा इत्युच्यते. एवं समासशास्त्रस्य आरम्भे एव विभाषा इत्युक्तत्वात् सर्वेषां समासानां वैकल्पिकत्वम्. अतएव तत्र यत्र नित्यसमासः आवश्यकः तत्र समासविधायके शास्त्रे एव किमुच्यते नित्यं समस्यते इति नित्यपदं
कुत्र वर्तते समासविधायके सूत्रे एव वर्तते तत्र किं कारणं समासानां सर्वेषामपि वैकल्पिकत्वात् अतः समासस्य वैकल्पिकत्वात् उक्तयोरुदाहरणयोः समासो न भवति समासयोग्यता तत्र अस्त्येव एवञ्च समासयोग्यता अस्त्येव इत्यतः उच्यते पर्युदासः समस्त एव उपलभ्यते इति प्रसज्यप्रतिषेधस्तु अत्र न पडः इत्यादौ च समासविकल्पात् असमासेऽपि अत्र अन्योन्याभावः फलितो भवति खडः पडः न भवति इत्यस्य खडपडयोः अन्योन्य अभावः अन्योन्याभावमाश्रित्य पश्चात् वक्ष्यते प्रसज्यप्रतिषेधस्तु समस्तो असमस्तश्चेति द्विविधः तत्र विशेष्यतया क्रियान्वयनियमात् सुबन्धेन असामर्थ्येऽपि असूर्यललाडयोः इत्यादि ज्ञापकात् समासः तदुक्तं प्रसज्यप्रतिषेधोऽयं क्रियया सह यत्र नान्य इति प्रसज्यप्रतिषेधस्तु समस्तः असमस्तश्चेति द्विविधः प्रसज्यप्रतिषेधस्य कदाचित् समासः भवति कदाचित् तु समासः न भवति इति प्रसज्यप्रतिषेधः समस्तः असमस्तोऽपि उपलभ्यते पर्युदासस्तु समस्त एव उपलभ्यते इति उक्तम् अत्र तु विशेषः प्रसज्यप्रतिषेधः समस्तः असमस्तश्च उपलभ्यते तत्र विशेष्यतया क्रियान्वयनियमात् अत्रैव उच्यते अत्र प्रसज्यप्रतिषेधस्तु क्रियया सह यत्र नान्य अस्माभिः पूर्वमेव उक्तं प्रसज्यप्रतिषेधः क्रियया सह यत्र नान्य क्रियया सह अन्वेति तत्र प्रसज्यप्रतिषेधः इत्युक्तम् एवञ्च नान्यः क्रियया सह अन्वयात् सुबन्धेन सामर्थ्यं नास्ति तथा च कथं तत्र समस्तः उपलभ्यते प्रसज्यप्रतिषेधस्तु कदाचित् समर्थः उपलक्ष्यते कदाचित् तु असमस्तम् इत्युक्तं कथं तत्र समासः भवति कथं तत्र सामर्थ्यं भवति उत्तरपदेन नान्य इति उच्यते तथा च नान्य उत्तरपदेनैव अन्वेति न तु एवञ्च अत्र नान्य क्रियापदेनैव अन्वेति प्रसज्यप्रतिषेधे नान्य क्रियया एव अन्वेति क्रियापदेनैव अन्वेति तथा च उत्तरपदेन उत्तरपदेन अन्वय अभावात् उत्तरपदेन सुबन्धेन तत्र सामर्थ्यं नास्ति प्रसज्यप्रतिषेध नान्यः उत्तरपदेन सुबन्धेन सामर्थ्यं नास्ति सामर्थ्याभावे समर्थपदविधि इत्यधिकारे उक्तः समासः तत्र कथं भवति इति चेत् तत्र उच्यते तत्र विशेषतया क्रियान्वयनियमात् सुबन्धेन असामर्थ्येऽपि सुबन्धेन सामर्थ्याभावेऽपि सुबन्धेन अन्वयाभावात् उत्तरपदेन अन्वयाभावात् सामर्थ्याभावेऽपि असूर्यललाडयोः इत्यादि ज्ञापकात् समासः किं ज्ञापकम् असूर्यललाडयोः दृशि तपोः इति सूत्रेण खश् प्रत्ययः विधीयते असूर्यललाडयोः दृशि तपोः असूर्यललाडयोः उपपदयोः दृश्यधातोः तप् धातोश्च खश् प्रत्ययः विधीयते एवञ्च उदाहरणं च उक्तम् असूर्यं पश्याः राजदाराः असूर्य इति शब्दे उपपदे दृश्यधातोः खश् प्रत्यये असूर्यं पश्याः इति रूपम् एवं ललाडन्तपः सूर्यः ललाडं तपति इति तापयति इति वा ललाडन्तपः तत्र ललाडशब्दे उपपदे तप् धातोः खश् प्रत्ययः
खश् प्रत्यय मुमागमे च ललाडन्तपः असूर्यं पश्याः मुमागमः तत्र श्रूयते इति। एवं च असूर्यललाडयोः दृश्यतपोः इति सूत्रेण असूर्यशब्दे उपपदे ललाडशब्दे उपपदे च क्रमेण दृश्यधातोः तप् धातोश्च खश् प्रत्यये मुमागमे असूर्यं पश्याः ललाडन्तपः इति रूपद्वयम् उक्तम्। तत्र प्रसज्यप्रतिषेध नञः असूर्यं पश्य इत्यत्र सूर्यं न पश्यन्ति इत्यर्थः। राजदाराः असूर्यं पश्याः भवन्ति इत्युक्तौ राजदाराः सूर्यमपि न पश्यन्ति किं पुनः अन्यपुरुषम् इत्यर्थः तत्र प्रतीयते। अतः सूर्यं न पश्यन्ति इत्यर्थः। तथा च पश्यन्ति इति क्रियायामेव कस्य अन्वयः नञः अन्वयः। सूर्यं न पश्यन्ति इत्यर्थस्वीकारात् नञः दृश्यक्रियायामेव अन्वयः न तु सूर्यशब्दे अन्वयः। नञः सूर्यशब्दे अन्वयः नास्ति तर्हि असूर्य इति रूपं तत्र समासो न स्यात्। समासाभावे असूर्य इति रूपमेव न स्यात्। कथं पुनः असूर्यशब्दे उपपदे दृश्यधातोः खञ्प्रत्ययः स्यात् इति। सूत्रेण च असूर्यशब्दे उपपदे दृश्यधातोः खञ्प्रत्ययः विधीयन्ते। तादृशविधानसामर्थ्यात् तत्र समासो भवति इति अवगन्तव्यम् इति भावः। एवञ्च किमुक्तम्? असूर्यललाडयोः दृश्यतपोः इति सूत्रेण असूर्यशब्दे ललाडशब्दे च उपपदे क्रमेण दृश्यधातोः तप् धातोश्च खश् प्रत्ययः विधीयते। असूर्यं पश्याः राजदाराः इति उदाहरणं, ललाडन्तपः सूर्यः इति उदाहरणं। तत्र असूर्यं पश्याः इत्यत्र सूर्यं न पश्यन्ति इत्यर्थः। तथा च नञः दृश्यधातोरेव अन्वयः न तु सूर्यशब्देन अन्वयः। सूर्यशब्देन अन्वयाभावे नञः सूर्यशब्देन सह सामर्थ्यं नास्ति। सामर्थ्याभावे च समासाभावे असूर्य इति रूपमेव न सिद्ध्यति। असूर्य इति रूपमेव नास्ति तर्हि असूर्यशब्दे उपपदे दृश्यधातोः खश् इति कथम् उच्यते? सूत्रेण तु एवम् उच्यते। एवञ्च तादृशसूत्र आरम्भसामर्थ्यात् अत्र समासो भवति। उत्तरपदेन सामर्थ्याभावेपि उत्तरपदेन सम्बन्धाभावेपि पर्युदासविषये कदाचित् अनेन ज्ञापकेन समासः भवति इत्युच्यते। अत एव तत्र असमर्थसमासः इत्युच्यते। पर्युदासेन सह यत्र समासः भवति तत्र असमर्थसमासः। सामर्थ्यं विना अपि समासः उच्यते। अनेन ज्ञापकेन सामर्थ्यं विना अपि तत्र समासः उच्यते इति। सूत्रे भाष्ये असूर्यललाडयोः इत्यादि ज्ञापकात् समासः तदुक्तं। प्रसज्यप्रतिषेधोऽयं क्रियया सह यत्र नञ् इति। अत्र क्रियापदं गुणस्यापि उपलक्षणम् इति बहवः। क्रियापदं गुणस्यापि उपलक्षणं। भाष्यकारेण प्रसज्य क्रियागुणौ ततः प्रतिषेधं करोति इत्युच्यते। प्रसज्य क्रियागुणौ तदनन्तरं प्रतिषिध्यते इति। तेन च भाष्यकारवाक्येन अत्र क्रियापदेन कस्यापि ग्रहणं भवति, गुणस्यापि ग्रहणं भवति। क्रियया सह यत्र नञ्, क्रियया सह गुणेन सह वा यत्र नञ् तत्र प्रसज्यप्रतिषेधः इति। क्रियाशब्देन क्रियाशब्दम् उपलक्षणमेव भवति। क्रियाशब्देन गुणस्यापि ग्रहणं भवति। तथा च यत्र नञ् क्रियापदेन गुणपदेन वा अन्वेति तत्रापि प्रसज्यप्रतिषेधः इति। अत्र क्रियापदं गुणस्याप्युपलक्षणम् इति बहवः। अत एव नञ्सूत्रे भाष्ये प्रसज्यायां क्रियागुणौ ततः पश्चात् निवृत्तिं करोति इति उक्तम्। उदाहरणं न अस्माकमेकं प्रियम् इति। नास्माकमेकं प्रियं। भाष्ये न तथा। भाष्ये तु
न नः एकं प्रियम् इत्येव भाष्यं। न नः एकं प्रियं। तत्र नः इत्यनेन द्वितीयनशब्देन अस्मत् शब्दस्य षष्ट्याः ग्रहणम्। अतः अत्र अस्माकम् इत्युक्तं। भाष्यवचनं न नः एकं प्रियम् इत्येव। तत्र नः इत्यस्य अस्माकम् इत्यर्थः। अतः अत्र ग्रन्थकारेण न अस्माकम् एकं प्रियम् इत्युक्तं। तत्र एकप्रियत्वं निषिध्यते। एकप्रियत्वं निषिध्यते। एकप्रियत्वे निषिद्धे अनेकप्रियत्वं सिद्ध्यति इत्यर्थः। तत्र गुणेन अन्वयः। सूत्रे भाष्ये उदाहरणं न अस्माकम् एकं प्रियम् इति। एकप्रियप्रतिषेधे बहुप्रियप्रतीतिः। एवं न सन्देहः नोपलब्धिः इत्याद्युदाहरणं गुणस्य। न सन्देहः असमस्त एव। नञ् प्रसज्यप्रतिषेधः समस्तो भवति असमस्तोपि भवति इत्युच्यते। अत्र असमस्त एव उच्यते। न सन्देहः। न सन्देहः इत्यत्र सन्देहशब्द सन्देह इति गुणः। अतः अत्र नञ् गुणेन युक्तः नञ्, न तु क्रियया युक्तः नञ्। तद्वदेव न उपलब्धिः। न उपलब्धिः गुणे कृते नोपलब्धिः। अत्रापि न उपलब्धिः इति असमस्त नञ्। तत्र उपलब्धिः गुणः, गुणेन युक्तो भवति नञ्। अतः प्रसज्यप्रतिषेधः। न सन्देहः न उपलब्धिः इति द्वयमपि असमस्तनञः उदाहरणं। तत्र सन्देहः उपलब्धिः इति गुणवाचकौ तयोः युक्तः नञ्। नञ् प्रसज्यप्रतिषेधनञ् गुणेन युक्तोपि भवति इत्यर्थः। सन्देहादीनां गुणत्वात्। क्रिय उदाहरणम् अनजिज गेहे खडो नास्ति इत्यादि। क्रियायाः उदाहरणं गृहे घटो नास्ति, न अस्ति। तत्रापि असमस्तः नञ्, न अस्ति। तत्र नञ् अस्ति क्रियायाम् अन्वेति। गेहे खडो नास्ति। घटकर्तृक अत्यन्त अभावः इत्यर्थः। अत्यन्त अभावादिकं पश्चात् वक्ष्यते। घटकर्तृक अत्यन्त अभावः इति गृहे घटो नास्ति इत्यस्य अर्थः। तत्र नञः अस्ति क्रियायाम् अन्वयः। पुनः अनजिज इत्येतत् उदाहरणम्। अनजिज द्वित्वविधायकं सूत्रम् अस्माभिः पठितं। सूधय उपास्यः इति स्थिते अनजिज इति सूत्रेण धकारस्य द्वित्वं भवति इति। तस्मिन् प्रकरणे अनजिज इति सूत्रं। तत्र अनजि इति समस्तः, न अच् अनच् अनजि इति समस्त एव। तथापि तत्र प्रसज्यप्रतिषेधः एव। समस्तः प्रसज्यप्रतिषेधः। गेहे खडो नास्ति इत्येतत्तु असमस्तः प्रसज्यप्रतिषेधः इति भेदः। अतः मया गेहे खडो नास्ति इति प्रथमम् उक्तम्। अनजिज इत्येतत् समस्तम्, अनजि इति समस्तम्। तत्र कथमर्थः उक्तः? अचः परस्य यरः द्वे स्तः न तु अचि इति। यरः अचः परस्य यरः द्वे स्तः। यरः द्वित्वं भवति इति प्रसज्य यरः द्वित्वं भवति, न तु अचि। अचि परे तु न भवति। अचि परे तु द्वित्वं न भवति। एवं प्रथमं प्रसक्तिः। अचः परस्य यरः द्वे वा स्तः इति प्रसक्तिः। एवं प्रसक्तिमुक्त्वा पश्चात् प्रतिषेधः उच्यते अनजि, न तु अजि इति। तत्र क्रियया न तु अजि, अजि परे तु न भवति इति भवति क्रियया सह नञः अन्वयः। अजि परे तु न भवति इति भवति क्रियया तत्र नञः अन्वयः। अतः तत्र प्रसज्यप्रतिषेधः नञ्, स च क्रियया युज्यते। तत्र समासोऽपि उच्यते। अस्तु तत्र प्रसज्यप्रतिषेधः। न अच् अच् अनच् तस्मिन् अनजि इत्युच्यते। तत्र प्रसज्यप्रतिषेधः एव अस्तु।
कुतः असमस्तः पर्युदास असमस्तः प्रसज्यप्रतिषेधः इत्युच्यते, पर्युदास एव अस्तु इति चेत् पर्युदासे सति कथमर्थः स्यात्? अजः परस्य यरः अनचि परे द्वेस्तः इति। पर्युदासे सति न अच अनच तस्मिन् अनचि इति समस्तपदं तत्र पर्युदासत्वं यदि स्वीक्रियते तर्हि सूत्रार्थः एवं स्यात्, अजः परस्य यरः अनचि परे देवास्तः इति। अनचि परे इत्युक्तौ तु अच् भिन्नत्वे सति अच् सादृश्ये परे इत्यर्थः सिद्ध्यति। पर्युदास सदृशग्राही, अतः अनचि परे इति यदि अर्थः स्वीक्रियते तर्हि अच् भिन्नत्वे सति अच् सदृशे वर्णे परे यरः देवास्तः इत्यर्थबोधः। एवञ्च को दोषः? अच् भिन्नत्वे सति अच् सदृशे परे इत्युक्तौ वर्णे इति न उच्यते। अच् भिन्नत्वे सति अच् सादृश्ये परे, अच् भिन्नत्वे सति अच् सदृशत्वं कस्यैव भवति? वर्णस्यैव भवति। अतः अच् भिन्नत्वे सति अच् सदृशे परे इत्युक्तौ हलिपरे इति सूत्रार्थः स्यात्। अजः परस्य यरः देवास्तः हलिपरे इति सूत्रार्थः स्यात्। वस्तुतस्तु न केवलं हलिपरे अपि तु यस्य कस्यापि परत्व अभावेपि तत्र द्वित्वम् आवश्यकं। किमपि न परत्वेन श्रूयते तथापि तत्र किम् आवश्यकं? द्वित्वम् आवश्यकम्। अतः वाक् वाक् क इति अन्त्यस्य ककारस्य द्वित्वम् उच्यते, द्वित्वं भवति इति। उच्चारणे व्यत्यास अभावात् अस्माभिः न उच्चार्यते इत्येव। वाक् इति अन्त्ये वर्तमानस्य ककारस्यापि द्वित्वं भवत्येव। तादृशद्वित्वसिद्ध्यर्थं किम् आवश्यकम्? अन्ते वर्तमानस्यापि यस्मिन् कस्मिन् वर्णे परे एव द्वित्वं भवति इति न वक्तव्यं। परत्व अभावेपि यस्यापि वर्णस्य परत्व अभावेपि किं वक्तव्यं? द्वित्वं वक्तव्यम्। अतः तत्र प्रसज्यप्रतिषेधः एव स्वीक्रियते, न तु पर्युदासः इति। क्रिया प्रसज्यप्रतिषेधः क्रियायाम् अन्वेति, तत्र समासोऽपि भवति इत्यस्य उदाहरणं भवति अनचिच इति सूत्रम्। अत्र क्रियापदं गुणस्यापि उपलक्षणमिति बहवः, अतएव नञ्सूत्रे भाष्ये प्रसज्यायं क्रियागुणौ ततः पश्चात् निवृत्तिं कुरुते इत्युक्तम्। उदाहरणं नास्माकम् एकं प्रियमिति, एकप्रियप्रतिषेधे बहुप्रियप्रतीतिः, एवञ्च सन्देहः न सन्देहः नोपलब्धिः इत्यादि उदाहरणं गुणस्य सन्देहादीनां गुणत्वात्। क्रियोदाहरणम् अनचिच गेहे खडो नास्ति इत्यादि। तस्य समस्तस्य तु अत्यन्ताभावः उक्तः। तस्य नञः प्रसज्यप्रतिषेध नञः समस्तस्य अत्यन्ताभाव एव अर्थः। पर्युदासः नञ् क्रियाया अन्वयः, तत्र समासश्चापि भवति। तादृशस्थले अत्यन्ताभावः अर्थः इति। असमस्ते तु अत्यन्ताभावो अन्योन्यभावश्च। असमस्ते तु पर्युदासः नञ् क्रियया सह अन्वयः, अतः समासो न भवति। तादृशस्थले कदाचित् अत्यन्ताभावः भवति, कदाचित् तु अन्योन्यभावः भवति। खडो न पडः इत्यादौ अन्योन्यभावः। असमस्तः खडो न पडः इत्यत्र खडो न पडः इत्युच्यते असमस्तः। तत्र असमस्तस्य तत्र खडो न पडः इत्यत्र अन्योन्यभाव एव गम्यते। खडः न पडः इति अन्योन्यभाव एव दृश्यते। तथा च किमुक्तं? पर्युदासः नञ् क्रियया अन्वेति, तादृशः पर्युदास प्रसज्यप्रतिषेधः नञ् क्रियया अन्वेति, तत्र समस्तः
असमस्तश्च दृश्यते समस्ते अत्यन्ताभाव एव अर्थः असमस्तस्य तु असमस्तस्य प्रसज्यप्रतिषेधस्य नान्यः तु अत्यन्ताभावो अन्योन्याभावश्च अर्थः इति असमस्तस्य तु अत्यन्ताभावो अन्योन्याभावश्च तादात्म्य इतरसम्बन्धाभावो अत्यन्ताभावः तादात्म्यसम्बन्धाभावो अन्योन्याभावो भेद इत्यर्थः अत्यन्ताभाव अन्योन्याभावयोः लक्षणमत्र उच्यते अत्र समस्तन अत्र प्रसज्यप्रतिषेधः नान्यविषयः प्रसज्यप्रतिषेधः नान्य समस्तः असमस्तोऽपि भवति इत्युच्यते न समस्तः चेत् अत्यन्ताभाव एव अर्थः असमस्तः चेत् अत्यन्ताभावः अन्योन्याभावश्च अर्थः इत्युक्तं तत्र अत्यन्ताभावः अन्योन्याभावः इत्यनयोः मिथः भेदः उच्यते अथवा तयोः लक्षणम् उच्यते तादात्म्येतरसम्बन्धाभावो अत्यन्ताभावः तादात्म्येतरसम्बन्ध अभावः तथा च तादात्म्यसम्बन्धाभावः अन्योन्याभावः इति तादात्म्यसम्बन्ध अभावः अन्योन्याभावः खडः न पडः इत्युच्यते तत्र खडपडयोः तादात्म्यम् अत्र निषिध्यते तादात्म्यसम्बन्धम् अत्र निषिध्यते तादात्म्यसम्बन्धस्य अभावः अत्र उच्यते खडो न पडः इत्यत्र खडपडयोः मिथः तादात्म्यसम्बन्धस्य अभावः उच्यते अतः तत्र अन्योन्याश्रयः तादात्म्य इतरसम्बन्धाभावस्तु तादात्म्येतरसम्बन्धाभावस्तु अत्यन्ताभावः इति तादात्म्यसम्बन्धाभावो अन्योन्याभावः भेद इत्यर्थः तथा च खडाद् भिन्नो भवति पडः खडाद् पडस्य भेदत्वं प्रतिपाद्यते अन्योन्याभावे भेद एव अर्थः असूर्यं पश्याः राजधाराः गेहे खडो नास्ति खडो न पडः इत्युदाहरणानि उक्तान्येव पुनः पुनः उच्यते असूर्यं पश्याः राजधाराः अत्यन्ताभावस्य उदाहरणं सूर्यकर्मक दर्शनप्रतियोगिक अभाववन्तः राजधाराः इत्यर्थः असूर्यं पश्याः सूर्यं न पश्यन्ति इत्युक्तौ सूर्यकर्मक दर्शनप्रतियोगिक अभाववन्तः राजधाराः दारशब्दस्य पुल्लिङ्गत्वात् अभाववन्तः राजधाराः इत्युच्यते सूर्यकर्मक दर्शनप्रतियोगिक अभाववन्तः राजधाराः इति सूर्यं न पश्यन्ति सूर्यमपि न पश्यन्ति इत्युक्तत्वात् तत्र किं भवति अत्यन्ताभावः भवति समस्तम् असूर्यं पश्याः इति असूर्यम् इति समस्तपदं तत्र अत्यन्ताभावं गम्यते गेहे खडो नास्ति तत्रापि अत्यन्ताभावः खडो न पडः इत्यत्र तु इदानीमेव उक्तम् अन्योन्याभावः इति इत्युदाहरणानि प्रागभावप्रध्वंसाभावौ तु न नान्यद्योत्यौ प्रागभावप्रध्वंसाभावौ तु न नान्यद्योत्यौ तथा च अत्यन्ताभावः अन्योन्याभावश्च नान्यद्योत्यौ प्रागभावप्रध्वंसाभावौ तु न नान्यद्योत्यौ इति अत्र उच्यते तत्र एवं सति अत्र विचारणीयं वर्तते पश्चादपि वक्ष्यते मया तु इदानीमेव उच्यते तत्र व्याकरणाध्ययनस्य प्रयोजनप्रतिपादनवेलायां किमुच्यते रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इत्युच्यते रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इत्युच्यते तत्र सन्देहशब्देन कीदृशस्य अभावस्य ग्रहणं सन्देहः इत्यनेन कीदृशस्य अभावस्य ग्रहणम् इति संशये यदि प्रागभावः इत्युच्यते तर्हि वैयाकरणानां कदाचित् एकस्मिन् काले संशयः स्यात्
तदानीमेव असन्देह इत्यस्य प्रागभावत्वं वक्तुं शक्यते। प्रागभावत्वे सति कदाचिदपि सन्देहः स्यात्, परन्तु वैयाकरणस्य कदापि सन्देहः न भवति, सन्देहः एव नास्ति। अतः प्रागभावत्वं वक्तुं न शक्यते। किन्तु कैयडेन तत्र प्रागभाव एव इत्युक्तं। तत् सन्देहः इत्यत्र सन्देहस्य प्रागभाव एव इत्युक्तं। नागेशेन च तत्र प्रागभावस्य संरक्षणमेव उच्यते इति, प्रागभावस्य संरक्षणमेव उच्यते इति च उक्तं। तेनैव नागेशेन अत्र उक्तम्। अत्र किमुच्यते? प्रागभाव प्रध्वंसाभावौ न नान्यवाच्यौ, न नान्यवाच्यौ इत्युच्यते। एवञ्च किं ग्राह्यम् इति चेत् तत्र उक्तं, तत्र कैयडेन उक्तं प्रागभावः इति। नागेशेन तु प्रागभाव इत्युक्ते कदाचिदपि वैयाकरणस्य संशयः स्यात्, सन्देहः स्यात् इति दोषापत्तिः। अतः प्रागभावस्य संरक्षणमेव इत्युक्तम्। इदानीम् अत्र तु नागेशेनैव उच्यते प्रागभावप्रध्वंसभावौ न नान्यवाच्यौ इति। एवञ्च नागेशस्य अयम् अभिप्रायः अत्र उच्यते, लघुमञ्जूषायां च उच्यते अत्यन्ताभाव एव तत्र असन्देहपदस्य अर्थः। रक्षोहागमलघ्वसन्देहः प्रयोजनम् इत्यत्र उक्तस्य असन्देहशब्दस्य कीदृश अर्थ एव? सन्देह अत्यन्ताभाव एव अर्थः। वैयाकरणस्य सन्देहः न जायते इत्यतः अत्यन्ताभाव एव अर्थः। तादृश अत्यन्ताभाव द्योतनाय एव प्रागभावस्य संरक्षणम् इत्युक्तम् इति मन्यते। तत्र च अत्यन्ताभाव एव उक्तः, परन्तु प्रागभाव इति कैयडेन उक्तं, प्रागभावस्य संरक्षणम् इति च उक्तं। प्रागभावस्य संरक्षणेन किं भवति? अत्यन्ताभाव एव फलति इत्येव अर्थः। भेद इति इत्युदाहरणानि प्रागभावप्रध्वंसाभावौ तु न नान्यद्योत्यौ। तत्र अत्यन्ताभावो विशेष्यतया तिङन्तर्थक्रिया अन्वयेव। अत्यन्ताभावः अन्योन्याभावश्च पर्युदासनान्यद्योत्यौ। तत्र अत्यन्ताभावः विशेष्यतया तिङन्तर्थक्रियान्वयेव। अभावः विशेष्यतया अन्वयति। विशेष्यतया कुत्र अन्वयति? तिङन्तार्थक्रियायाम् अन्वयति। क्रियायाम् अन्वयति, सद्यप्रतिषेधः क्रियायाम् अन्वयति इत्युक्तं। तत्र तिङन्तार्थक्रियायां विशेष्यत्वेन अन्वयति। अत्यन्ताभावः विशेष्यत्वेन तिङन्तार्थक्रियायाम् अन्वयति, न तु विशेषणत्वेन। विशेषत्वेन तिङन्तार्थक्रियायाम् अन्वयति, क्रियायाम् अन्वयति। नञर्थ अत्यन्ताभाव विशेष्यकबोधे तिङ् समभिव्याहृत धातुजन्योपस्थितेः कारणत्वात्। नञर्थ अत्यन्ताभाव विशेष्यकबोधे, नञर्थ अत्यन्ताभावः तादृश अत्यन्ताभाव बोध विषये, अत्यन्ताभाव विशेष्यक बोधे, नान्यबोध्यः अत्यन्ताभावः तादृश अत्यन्ताभावस्य विशेष्यतया बोधे च तिङन्त समभिव्याहृत धातुजन्य उपस्थिति। तिङन्त समभिव्याहृत तिप्पतसचि इत्यादि तिङ् समभिव्याहृत धातुजन्योपस्थितिः कारणं। धातुजन्योपस्थितिः, धातु पश्चात् तिप्, तिपादि समभिव्याहृत धातुजन्योपस्थितिः कारणम् इत्युच्यते। तथा च अत्यन्ताभावः नञर्थः, तद्विशेष्यत्वेन बोधः आवश्यकः। नञ् अत्यन्ताभावबोधकः प्रसज्यप्रतिषेध नञ्। तत्र तादृश नञः विशेष्यत्वेन बोधः आवश्यकः। तादृश विशेष्यकबोधं प्रति किं कारणं? तत्र कारणं
തിങ് സമഭിവ്യാഹൃത ധാതുജന്യോപസ്ഥിതി കാരണം. തിങ് സമഭിവ്യാഹൃത തിപാതി സമഭിവ്യാഹൃത ധാതുജന്യോപസ്ഥിതി കാരണം ഇത്യുക്തത്വാത് കാരണത്വാത്. തഥാ ച ഘടോ നാസ്തി ഇത്യാദൗ ഘടകർത്തൃക സത്താപ്രതിയോഗികോ അഭാവ ഇതി ബോധഃ. ഘടോ നാസ്തി ഇത്യുച്യത്തെ. തത്ര നാസ്തി ന അസ്തി. ന ഇതി അഭാവസ്യ വിശേഷ്യതയാ കുത്ര അന്വയഃ. ന ഇതി നിപാതസ്യ നിപാതാർത്ഥസ്യ അഭാവസ്യ വിശേഷ്യതയാ ക്രിയായാം അന്വയഃ. ഏവം ക്രിയായാം അന്വയ നഞ്ഞർത്ഥക്രിയ തിങ്ങർത്ഥക്രിയായാം അന്വയഃ. ഏവം അന്വയാത് ഘടോ നാസ്തി ഇത്യാദൗ ഘടകർത്തൃക സത്താപ്രതിയോഗികഃ അഭാവ ഇതി ബോധഃ. ഘടകർത്തൃകः അഭാവः. കസ്യ അഭാവः? അസ്ഥിക്രിയായാः അഭാവः. അർത്ഥാത് അസ് ധാതു അസ്ഥി അസ്തിത്വ പ്രതിയോഗികാക അഭാവः. നനഃ ഘടകർത്തൃക സത്താ പ്രതിയോഗിക അഭാവः. നഞ്ഞ് കർത്തൃകः സത്താ പ്രതിയോഗിക. സത്ത ഇതി അസ് ധാതോരർത്ഥः. സത്താ പ്രതിയോഗിക അഭാവः ഇതി ബോധः ജായത്തെ. അതയേവ അഹം നാസ്മി ത്വം നാസി ഇത്യാദൗ ഘടൗ ന സ്തഃ ഘടാ ന സന്തി ഇത്യാദൗ ച പുരുഷവചന വ്യവസ്ഥ ഉപപദ്യത്തെ. അതയേവ ഇത്യസ്യ നഞഃ നഞർത്ഥ അത്യന്താഭാവസ്യ നഞർത്ഥ അത്യന്താഭാവസ്യ വിശേഷതയാ ബോധകത്വേ തിങ് സമഭിവ്യാഹൃത ധാതുജന്യോപസ്ഥിതി കാരണം ഇത്യുക്തത്വാത്. അഥവാ നഞർത്ഥസ്യ അത്യന്താഭാവസ്യ ക്രിയായാം അന്വയഃ ഇത്യുക്തത്വാത്. നഞർത്ഥസ്യ അത്യന്താഭാവസ്യ ക്രിയായാം വിശേഷ്യത്വേന അന്വയഃ. ക്രിയായാം വിശേഷ്യത്വേന അന്വയഃ ഇത്യുക്തത്വാത് അഹം നാസ്മി ഇത്യാദൗ പുരുഷവ്യവസ്ഥ സംഭവതി. അഹം നാസ്മി ത്വം നാസി ഇത്യാദൗ പുരുഷവ്യവസ്ഥ ഉപപദ്യത്തെ ഇതി. നഞ്ഞ് ദൗത്യഃ തത്ര അത്യന്ത അഭാവः. സഹ അത്യന്ത അഭാവः കുത്ര അന്വേതി? അസ്തി ക്രിയായാം അന്വേതി. ക്രിയായാം അന്വേതി. അസ്മത് ശബ്ദസ്യ തോ തിപാദിന ആഖ്യാതാർത്ഥേന കർത്ര സഹ അന്വയഃ. അസ്മത് ശബ്ദസ്യ തോ കേന അന്വയഃ? കർത്ര അന്വയഃ. തിങ് വാച്യേന കർത്ര അന്വയഃ. एवं च कर्त्रा युष्मत् शब्दस्य अस्मत् शब्दस्य च अन्वयात् तिङ्वाच्यकारकवाचित्वं तत्र सिद्ध्यति. अस्मत् शब्दस्य तिङ्वाच्य कर्त्रा अन्वयः. तिङ्वाच्य कर्त्रा अन्वयात् तत्र किं सिद्ध्यति? तिङ्वाच्यकारकवाचित्वम् अस्मत् शब्दस्य सिद्ध्यति. अस्मत् शब्दस्य तिङ्वाच्यकारकवाचित्वात् सामानाधिकरण्यं वर्तते इति अस्मत् शब्दः अत्र उच्यते. तत्र अस्मद्युत्तमः इति सूत्रेण उत्तमपुरुषः सिद्ध्यति. तद्वत् त्वं नासि इत्युच्यते. त्वं न असि. तत्र नञः धातु उपस्थाप्य क्रियायाम् अन्वयः. युष्मत् शब्दस्य तु तिङ्वाच्य कर्तरि अन्वयः. तथा च युष्मत् शब्दस्य कर्तरि अन्वयात् तत्र युष्मत् शब्दस्य कर्तुः च तिङ्वाच्यकारकवाचित्वं सिद्ध्यति. तिङ्वाच्यकारकवाचित्वं कस्य सिद्ध्यति? युष्मत् शब्दस्य सिद्ध्यति. तिङ्वाच्यकारकवाचित्वं युष्मत् शब्दस्य सिद्ध्यति इति युष्मत् शब्दस्य कर्तुः च सामानाधिकरण्यं भवति. एवं सामानाधिकरण्यात् तत्र मध्यमपुरुषश्च सिद्ध्यति. तद्वत् एकारमपि
वक्ष्यामि। तत्र अहं नास्मि इत्युच्यते। न अस्मि इति निषेधद्योतकः नञ्, प्रसज्यप्रतिषेधः नञ्, तस्य अभावः अर्थः। तत्र अभावद्योतकः सः नञ् अस्ति क्रियायाम् अन्वेति। न अस्ति इति अस्ति क्रियायाम् अन्वेति। अस्मत् शब्दस्तु तिङ्वाच्य कर्तरि, तिङ्वाच्ये कर्तरि अन्वेति। अतः अस्मत् शब्दस्य कर्तुः तिङ्वाच्यस्य च तिङ्वाच्यकारकवाचित्वं, कारकवाचित्वं कर्तृवाचित्वं, तिङ्वाच्य कारकवाचित्वं कर्तृवाचित्वं अस्मत् शब्दस्य सिद्ध्यति। अतः अस्मत् शब्दे समीपे प्रयुज्यमाने अप्रयुज्यमाने च किं भवति? उत्तमपुरुषः भवति। तद्वत् त्वं न असि इत्यत्रापि प्रसज्यप्रतिषेधः नञ्, तत्र प्रसज्यप्रतिषेधः नञ् क्रियायाम् अन्वेति, अस्ति क्रियायाम् अन्वेति, युष्मत् शब्दस्तु कर्तरि अन्वेति। अतः तत्रापि युष्मत् शब्दस्य तिङ्वाच्यकारकवाचित्वं वर्तते। तिङ्वाच्यकारकवाचित्वात् तत्र अस्मै युष्मद्युपपदे स्थानिन्यपि मध्यमः इति मध्यमपुरुषश्च सिद्ध्यति। यदि अभावः तत्र वाच्यः तर्हि अथवा विशेषणत्वेन अन्वयः तर्हि कस्य विशेषणत्वेन अन्वयः? तत्र प्रसज्यप्रतिषेधवाच्य प्रसज्यप्रतिषेध नाम नञः विशेषणत्वेन अन्वयः तर्हि अत्र पुरुषव्यवस्था न सिद्ध्यति इति उच्यते। तद्वत् वचनव्यवस्थापि न सिद्ध्यति इति उत्तरभागेन उच्यते।